శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపదేః పురుషోత్తమస్య శ్రీభూమి నీలా సమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికలని ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. तस्मै समस्त वेदार्थ विदे विघनसे नमः. प्रतिस्मृतिनिधे पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्त्यदकं शुद्धं वन्दे श्रीभुनोर्नवं. प्राणानायम्याम् ओं भूः ओं भुवः ओं स्वः ओं माः ओं जनः ओं दभः ओं सत्यम् ओं दत्सुद्रवरेहिण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ओमापो ज्योतिरसामृतं ब्रह्म भूर्भुवस्वरम्. अस्यां शुभतिथौ
असदेव देवस्य भगवतो नारायणस्य श्रीपदेवतमस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सक्रमाङ्गं स्थण्डिल परिधिपरिसनादि सर्वावृत्तन्त्रवशद्धं शान्तत्थं स पुण्यावाचकर्मरिष्यादं निर्विघ्नप्रसाप्यर्थं विश्वक्सेनादनं तदङ्गपूर्वे कलशाराधनं करिष्ये। ओं धरा सप्तशमांशेषु सरस्वरिषु विभूतेषु अभोविरण्हन् मदिपादेशे गुरुणां ताकं सुचरकं सुशर्मा इदमापस्वा शुभमा शान्ता शान्तमा शुभा शुभमा पोता पोतमा पुण्या पुण्यमा मेध्या मेध्यतमामतां दृशाः पोता ब्रह्म पवित्रेण पोता सूर्यसरस्वतिः आपो वायुगं सर्वं विश्वा भूतान्यवः प्राणावाप प्रजापो नमा भवदाप सम्राडापो विराडाप स्वराडाप छन्दाविश्वापो ज्योतिविश्वापो यजविश्वाप सत्यमाप सर्वा देवतापो भूर्भुवस्वरापोम् अस्मिन् कुम्भेङ्गासिद्धिरावाहयामि एतेषु वर्णे सहस्रमिज्ञापाठाभिधाः पुरुत्र तेभ्योऽनन्द्रसदातु विष्णुऋष्वे देवामुञ्चन्तमतु स्वस्त्या वरुणमावाहयामि बृहस्मावाहयामि रक्तामृतमावाहयामि यादस्मृतिमावाहयामि वरुणाय नमः वरुणस्येदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचूर्णं समर्पयामि एते प्रतस्त्रोत्र्याभरण भवेतपुष्पगन्धधूपदीपालङ्कारार्थाः इमे अक्षताः सर्वोपचाराः सर्वतीर्थ्यालं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिना करिष्यवानसकर्मणा निर्विघ्नेन विश्वक्सेनाराधनं करिष्ये विश्वक्सेनन्ददर्बाहुं शङ्खचक्रसमन्वितं याप्तिं सङ्केतं सुस्पर्धावाहनं पूर्वाषाढोद्भवं देवं दक्षिणाकमच्चेत् आग्नेयस्माद्दामेत्वाश्वेदात्तमेतोत्सम्भोः वैराजन्तस्तन्दत्तां वृक्षां दिशाविधानावनादि रामे स्थान् दातों भूः पद्मागान्मण्डले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सूत्रवतीमावाहयामि वामेयामावाहयामि तत्पत्नी विश्वक्सेनस्येदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि। विश्वक्सेन स्मृता राजा भगवान् सर्वकर्मणा तस्मान्यानुभासेता कर्मणान् विघ्नान्ति आरम्भे कर्मणान् पुष्टे विज्ञानान् प्रसमाप्य कुर्यात् सुप्रभातस्य विश्वक्सेन सपूजनं भगवद्ब्रह्मण्याः पुण्यः पुण्यां वाचयिष्ये ओं वाचतां सुपुण्याहं करोमि कुरुष्वास्तप्रोक्षतमस्तु प्रजापतिप्रेतां प्रेतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुतयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुतयः शुभानि वर्धन्तां वर्धन्तां शुभानि ओं मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधाम्भिः इदं विष्णुचक्रमे त्रिधानि देवनं समूढमस्वागं सरे त्रीणि पदावचक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि वसुदेत आवृतानि वसुषि इन्द्रस्येजसखाः तद्विष्णोः परमं पदं सदा संसूर्यः दिवि वचिक्ष्णातुं तद्विप्रासो वन्यवाचार्ध्रवागं दस्वन्ते विष्णोः पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदाश्चर्यस्य प्रगं सदे द्रविणोदा वीरविदेशन्नो द्रविणोधाराः अस्ति दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्कर्वितमविषं यदा वै सूर्यवदेति यत् नक्षत्रं नेति यावत् तत् सूर्यो गच्छेति यत्र धन्यं वस्येति तावत् गुरु तत्कारी स्यात् पुण्याः यवकृते ओं भूवति पुरोक्तमुष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डितपरिधिप्रसनः सुरोत्तन्त्रविषद्धितं शान्तत्वं स पुण्यावाचर्मणि पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु कर्मण पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु कर्मण पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु स्तनेन्द्रोऽर्थस्वास्तनः पूषाश्वेदाः स्वस्तिनस्तार्क्ष्वर्ष्णेमि स्वस्तिनो बृहस्पतिर्ददातु ओं भूवति पुरोक्तमुष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डितपरिधिप्रसनः सुरोत्तन्त्रविषद्धितं शान्तत्वं स पुण्यावाचर्मणि स्वस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति कर्मणस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति कर्मणस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति वृद्ध्यास्माभिनं समं सद्यां तं देवं तद्धेन्नोऽस्तु अनुराधान् हविषावृध्यन्तः शतञ्जीवेम सदस्वीराः ओं भूवद्दिपुरोक्तमुष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डितपरिधिप्रसनः सुरोत्तन्त्रविषद्धितं शान्तत्वं सा पुण्यावाचनं रुद्धिं ब्रवन्तो अब्रवन्तु कर्मरुद्धतां कर्मरुद्धिं ब्रवन्तो अब्रवन्तु कर्मरुद्धतां कर्मरुद्धिं ब्रवन्तो अब्रवन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्याः समृद्धिः आपोष्टामयभोस्थानम् उच्चेतादनां महेरण चक्षे योपस्वदमोर्धस्तस्य भार्यतेनः पुष्टिर्मात्रः तस्मारङ्गमापो शिक्ष्या जनुधा आपो जनेथाजनः हिरण्यवर्णास्यः पावकायाः जातः कस्य भोजाः सुन्दरः अग्निया गर्भं द्रविरूपास्तानः पश्यस्योना भवन्तु पौमानस्वर्जनः पवित्रेण विचर्षणिः यः पोता समनात्मा पुनन्तमा देवजनाः पुनन्तमनवाधिया पुनन्त विश्वायवः जातवेदः पवित्रोते पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा वृणु येन देवाः पवित्रेण आत्मानं प्रति सदा तेन सहस्रधारेण पावमान्यः पुनन्तमां प्राजापत्यं पवित्रं यतोऽद्यां गम्भीरण्यं तेन ब्रह्मविदावयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीते सहमाप्नातु स्वस्त्यावरणसमीचाः यमो राजाः प्रमणाभिः पुनात्मा जातवेदामूर्जयन् द्वाप्नातु
तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञवती दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातुभीषणं षण्णोऽस्तुतिपदेः षण्चतुष्पदे ॐ शान्तिः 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 प्राच्याहान्ति देवार्तिरामार्जयन्तां दक्षिणायान्ति स्मासाः पितरामार्जयन्तां प्रदीक्षाहान्ति गृहाः पशुमार्जयन्तां उदीहीत्यान्तिशा बोहिदेव वनस्पतिमार्जयन्ताम् ऊर्ध्वायाहामिति यज्ञसंवत्सरो यज्ञवतिर्मार्जयन्ताम् अधोदराद्रे नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतां हीयानात्मा गुहायां नीतोऽस्यन्तोः तमः कथं वसति वीतशोको धातुप्रसादान् महिमानमीशं वास्तोःस्पदे प्रजानि यस्मान् स्वाविशोनमिव भवानः यत्ते महे प्रजन्नो शश्वस्य नेद्यपदे षण्चतुष्पदे वास्तोःस्पदे शग्मया संसदा ते सक्षेमे शरण्यागात्मत्याः आवक्षेमतयोगी वृन्नो यूयं पादस्वस्तविस्तधानः अमीवः वास्तोःस्पदे विश्वारूपाण्याविशन्ने प्रकाश सेवयेधिनः अनोरणीयान् महतं हीयानात्मा गुहायानि दास्यन्तोः तमः कथं वसति वीतशोको धातुप्रसादान् महिमानमीशं सप्तः प्राणाः प्रभवन् सप्ताः सप्तास्य समितः सप्तजिह्वाः सप्त इमे लोकाय चरन्ति प्राणा गुहास्यां निहिताः सप्त सप्त अतः समुद्रागिरियत् सर्वे सान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयोरसाश्च तेनेषु भूततिष्ठत्यन्तरात्मा ब्रह्मादेवानां पदवीः कवीनां ऋषर्वप्राणां वैश्वा मृगानां सेनागृध्राणागृसैतर्वणानागृसोमः पवित्रमत्येतिरेपन्ने वरुणान्मः शिक्षणान्मः पुनः पाद्याचं सर्पयामि वरुणान्मः शिक्षणार्थापासा गुडाभरणीयदयान् ताम्बूलं समर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि शोभनार्थं क्षमाय पुनरागमनाय च षण्णोन्धत्तां तपसोर्जोर्तां स्वयंभरग्रीं तीं ताय
नागराजमावाहयामि सहस्रेशमावाहयामि शेषमावाहयामि अनन्तमावाहयामि परिसरदेवताभ्यो नमः इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाज्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि हरिः ओं स्वस्ति नः वेदां विश्वनाभगः स्वस्ति देवेन्द्रनरुणः स्वस्ति पूषां सरोदादनः स्वस्ति द्यावाः पृथिवी सुचेतनाः स्वस्तेः वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्तेः स्वस्ति आदित्यासोः भवन्तनः विश्वेः देवानोः अद्या स्वस्तेः वैश्वानरोपसरग्निः स्वस्तेः देवाः वन्द्रभः स्वस्तेः स्वस्ति नः रुद्रः पात्तमसः स्वस्ति मित्रावरणा स्वस्ति मध्यरेवती स्वस्तिरीन्द्रश्च अग्निश्च स्वस्ति नः इते कृधि स्वस्ति बन्धामनुसरेम सूर्या चन्द्रमसामिव पणथताघ्नता जानता सङ्गमेमहि स्वस्तेनन्तार्क्षमृष्टनिं महद्भूतं वायुसं देवतानाम् असुरघ्नमिन्द्रसकं समत्सु बृहद्यसोनावं वारुहेम अम्हों च माङ्गिरसञ्जयं च स्वस्त्यात्रेयं मनसादिताक्षं प्रेतपानिशरणं प्रपद्ये स्वस्तं बाधे स्वभयन्नोऽस्तु शुभगं शुभम्
ओं येतोन्मिन्द्रं स्वाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाहा रुद्धांशं शुद्धाशीर्वाहान् मोक्तु मयि देवाद्रेणमाजन्ता मय्यासीरस्तु मयि देवहूति श्याम तन्वासुवीराः महीजन्तव्यान् हव्यागोतिसत्यामनुसौम्यस्तु ये नवमानिगाहं कथमर्चनाहं विश्वे देवासो अधिभोजता मे उद्ध्वन्यमानमस्यामेध्यां पाप्मानं भजमानस्यन्तु शिवानस्सन्तु प्रजस्यन्नो माता पृथिवीतोकसाता जातवेद भुवनश्रेतैः अग्निमश्वद्धाधव्यवागं शमीगर्भार्जने अन्व्योम्य अभूः गुदःपदिको गलयोन्रग्नि गुदैसमिद्धोगदमस्यान्नं गुदः पुजस्वासहितो सुजया यक्षदेवान् आयुर्दाहाग्ने हविशोषाणो गुदःप्रदिको गुदयोनिरेधि वरं पीत्वामचार्गव्यं पितेवत्रवृक्षदादिमम् उपावरोहजातवेदः पुनस्तं देवेभ्यो हव्यं मनप्रजानन् आयुः प्रजामरिमस्मादे स्रदीति अनोद्रोणे ऐतेन मन्यस्वा अनुतेन मन्यस्वा सरस्तेन मन्यस्वा दिशोदप्रसवा ब्रह्मजज्ञानं ब्रह्मप्रसादिमस्रच वेनावः सबुद्ध्याप्मास्विष्टा सश्चोन्मदस्वः ब्रह्माणमवायं प्रजापतिमवायं ममवा हिरण्यर्मावाहयामि ब्रह्मस्येदमासनं सोमोधेनुं सोमर्वन्तमा सोमो वीरं कर्मणि दातु साधन्यं थिगं सभयं पितृश्राणं रता तस्मै सोमावाहयामि ज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि देवतावध्यत्तन्नागसविष्टेजमानोऽस्तु सप्तर्षीणागं सुता मित्रलोकस्तत्रयं यज्ञं यजमानशदेः ओं प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यत्तन्नागसविष्टेजमानोऽस्तु सप्तर्षीणागं सुता मित्रलोकस्तत्रयं यज्ञं यजमानशदेः ओं प्रोक्ष पवित्रेः स्तो वैष्णव्येस्तो यज्ञेः स्तो वायुभूतेस्तो विष्णुर्मनसा भूतेस्तो यज्ञस्य पावनेस्तः परसर पवित्रेः स्तो वैष्णव्यो देवसोतपसपनात्वच्छिद्रेण पवित्रेण वसोत्सूर्यसरस्वराभो देवीरग्रे भो अग्रिम इमं यज्ञं नेताग्रे यज्ञपतिं दत्तैष्पाणीतौ ततोर्जयुजमिन्द्रिणीध्वं पुत्रतोर्जय प्रोक्षितास्था विष्णवे नमः विष्णोस्तु पोषि दक्षिणतो विष्णोस्तु पोषि विष्णोस्तु दत्तां देवेभ्यो विष्णोस्तु पोषि ददासि गदासि ध्रुवासि तारणासि वानस्पत्यो देवेभ्यः सन्दस्व ब्रह्मण्डपः प्रणेष्यामि यजमानवातमिच्छा प्रणयज्ञं देवतावध्यत्तन्नागसविष्टेजमानोऽस्तु सप्तर्षीणागं सुतामित्रलगस्तत्रिमं यज्ञं यजमानच्छदेः ओं प्रणय सोमापः प्रणेष्यामि यजमानवातमिच्छा प्रणयज्ञं देवतावध्यत्तन्नागसविष्टेजमानोऽस्तु सप्तर्षीणागं सुतामित्रलगस्तत्रिमं यज्ञं यजमानच्छदेः ओं प्रणय दक्षप्रेतो ब्राह्मण तीर्थेन प्रजातमवाहयं ब्रह्माणमवाहयं इन्द्रमवाहयम् अग्निमवाहयं सोमवाहयम् सोमवाहयामि अग्निशमवाहयं प्रजातमवाहयं ब्रह्माणमवाहयम् इन्द्रमवाहयं सोनावाहयं मृतमवाहयं रुद्राणवाहयामि अपस्पृश्य ओं श्री महाविष्णुमवाहयं बृहस्पतिमवाहयं मित्रमवाहयं वरुणमवाहयामि आदित्यमवाहयामि विष्णुमवाहयामि पूषाणमवाहयं कक्षमवाहयामि कक्षदेवस्वामवाहयामि औपासने यज्ञमवाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठनपान्द्राष्ठनपाग्नेष्ठनपा सोमाष्ठनपामि अग्नेष्ठनपा सोमाष्ठनपाग्नि सोमाहाभ्याण्डष्ठनपामि प्रजापतेष्ठनपां ब्रह्मणेष्ठनपाम् इन्द्राष्ठनपां वसुभ्योष्ठनपां मरुद्भ्यो जुष्टनरपां रुद्रेभ्यो जुष्टनरपामि अपस्पृश्य श्री महाविष्णुमेष्ठनपां मित्राष्ठनपां वरुणाष्ठनपामि आदित्येभ्यो ष्ठनपां सिभ्याण्डष्ठनपां पूष्णेष्ठनपां कक्षाष्ठनपामि कक्षदेव सोमाष्ठनपाम् औपासनेज्ञाष्ठनपामि यज्ञदिष्वेभ्यो देवेभ्यो जुष्टनरपामि आज्यं त्रिपतिश्रियामि चरन् त्रिपतिश्रियामि अग्ने ज्योतिषि समिधस्य स्वाहा अमृतं स्वारणुमि अन्तर्तारातयः प्रतिष्ठारक्षप्रतिष्ठारातयः चिक्पतिस्वाप्नः त्वच्छद्रेण पवित्रेण वसो सूर्यस्तरस्मै स्वाहा वाक्पतिस्वाप्नः त्वच्छद्रेण पवित्रेण वसो सूर्यस्तरस्मै स्वाहा देवस्वासविदाप्नः त्वच्छद्रेण पवित्रेण वसो सूर्यस्तरस्मै स्वाहा मूलाग्राभ्यां तस्पर्शयित्वा अध्यक्ष धेनुसन्तु इंद्राय नमः वरुणाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्नये नमः जातवेदसे नमः सहोसे नमः वीरप्रसे नमः पंक्तिरासे नमः विशत्प्रिये नमः वैश्वानराय नमः अग्निपुरुषाय नमः तेन मन्यस्वानमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसुविदप्रसुवा षष्टिशतसहस्राणि समक्षमरुद्धमानया ऐन्तेत्मा आत्माजात् वेदस्तेनेत्तु सबद्धेजेत्वते जास्मान् प्रजा पुष्पब्रह्मोत्सेनान्नाद्येन समेधयासु नोपासनाडुण्डे ब्रह्मन् समृद्धम् आधास्ति आधस्वामेधे स्वाहा वायुव्यादाग्नेयान्तं प्रजापते स्वाहा नित्यादेशानान्तम् इन्द्राय स्वाहा अग्नेय स्वाहा सोमाय स्वाहा अग्नि सोमाभ्याग स्वाहा प्रजापते स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा
औपापस्पृश्य ओम श्री महाविष्णुवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा शिभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षे सोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदिश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम सो स्वाहा ओम भूर्भुव सो स्वाहा तेन मग्रस्था नमतेन मग्रस्था सरस्तेन मग्रस्था देवसहितप्रासावीः ओम भूतिविरोत्तिष्ठायामस्यां श्रीनिवास स्वामिनः वैवाहिकोत्सर्माङ्गम् आघार होमान्ते सर्वमन्दिरमुपरि यातृणात् प्रायस्तात् सम्मतो दिवादिविष्णुं भोष्ये तेन मनिस्वा नमतेन मनिस्वा सरस्तेन मनिस्वा देवसहितः प्रसवा ओम मतो देवाहुन्दतो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रिधानि देवदं समूढमस्वागं श्रे स्वाहा त्रीणि पदावचक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्येतो आवृतानि वस्वसै इन्द्रस्य जसखा स्वाहा तद्विष्णोः परमं पदं सदा पश्यन् सूर्यः दिव्येव चक्षुरात् स्वाहा तद्विप्रासो पुण्यवोजार्ध्रभागं तत्सविन्दते विष्णोर्यत्परमं पदं स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम सो स्वाहा ओम भूर्भुव स्व स्वाहा एतेन नमः हनुमते नमः सरस्वते नमः देवसवितः प्रासावीः దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గగ్గన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నల కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే నగవులు నగుకొండ నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పోగి కురులు దిద్దేరు ఒకరొకరు తగనత్తాలు చూపరి తతితో బాగాలీయరే తగనత్తాలు చూపరి తతితో బాగాలీయరే మొగరుదేర కస్తూరి ఉండలీయరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి
ब्रह्माण्डस्य महाजलौघस्य मध्ये परिभ्रमाणानाम् अनेककोटिब्रह्माण्डानां एकतमे पृथिव्यप्तेजो वायुवाकाशाहङ्कारमदव्यक्ताख्य सप्तावरणेरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह गुर्मानन्ताष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतन दल प्रदल महादल सातल तलातल सप्तपादाक्ष सप्तलोकानां मूर्धभागे भूलोक भोर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सप्तलोकाक्ष षल्लोकानां अधोभागे महानारायमाणस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामनकुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दण्डसण्डादण्डोत्तम्बिते अमरावती तेजावती संयमनी रक्षावती सिन्धुमती गन्धवत्यलकावती यशोवती इत्यष्टदे उपरि विराजिते इन्द्राग्नेयमनिरतिवर्णवायु कुबेरीशानाख्याष्टलोकपालक परिपालिते लोकालोकचलवलयिते लवणेक्षुसुरा सर्पितधिक्षीरशुद्धारकाख्य सप्तान्नवपरिवृते जम्बूप्लक्ष्यचक्रं च सागसान्मणि पुष्कराकाख्य सप्तद्वीपद्वीपति माहेन्द्रमलय सहदृष्टमदृष्टमद्विन्द्यपदयात्राख्य सप्तकुलपर्वतविराजिते भारत किं पुरुषहारीलावृतभद्राश्वकेतुकमालकरमणककुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेक जन्म जन्मनि जाये दक्षिणपर्यन्तं बाल्ययौवनगौमारवार्धेश्वरादि प्रकाशे च आवृत्तनावृत्त महापातकादि समस्त दुर्दक्षार्थं दशपूर्वेषां दशापरेषां मत्वंशानां मातृवंशानां सर्वेषां पितॄणां कुम्भीपाकलोहितदामा सङ्घातपकालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं गतराशेर्वत्सहस्रावसाने एकैकतलापकृष्णक्रमेण सर्वराष्ट्रपकरसम्मितकाले श्रीहरिलोके निवासिद्ध्यर्थं त्रिगुणिकृताग्निष्टोमत्रात्ताप्तौर्यामशान्तवनवाजपेयपौण्डरीकाश्रमेधारी शतकृतपुण्यफलावात्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थम् परव्यूहमन्तर्याम्यर्चावतारस्वरूपरूपमैः भृग्वादिभिर्मन्मादिभिर्दिव्यवशिष्ठादिवित्तगृह कन्यादानकल्पोक्त कन्यादान महादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रकलापद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस अगमोक्तप्रकारेण आङ्गेरसबारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य परव्यूहवन्तर्यामि अर्चावताररूपस्य श्रीमहाविष्णोः परब्रह्मणोर्नप्त्रे आङ्गेरसबारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशादि उत्पत्तिस्थितिरेकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गेरसबारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृम्बित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गेरसबारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय कौस्तुभालङ्कृताय दिव्यपीताम्बरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्ययवन स्वाभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवणनक्षत्रे मकररासु जाताय श्री श्रीनिवासस्वामी परब्रह्मणे वराय ऋग्यजसामधर्वण सकलवेदाध्यायिनीं भार्गवच्चवनाप्नवान और्वैदलपञ्चार्षे प्रवराणित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना संसेवित पादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीं अनन्तगुणात्मिकां भृगो सङ्कल्पतनयां भार्गवीं उत्तरफल्गुनी नक्षत्रे कन्यारासु जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां वृणीद्वमे दास्यामि। ऋग्यजसामधर्वण सकलवेदाध्यायिनीं काश्यपावत्सारणे ध्रुवत्रयार्षे प्ररान्वित
కాశ్యపసుగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం కశ్యప ప్రజాపతేః సంకల్పతనయాం కాశ్యపీం రేవతీ నక్షత్రే మీనరాశో జాతాయాం శ్రీ భూదేవీ నామ్నీం ఇమాం కన్యాం వృణీత్వమే దాస్యామి. కన్యాం కనసంపన్నాం కనకాభరణేరుదాం దాస్యాం విష్ణవే తుభ్యం బ్రహ్మలోకం జిగీర్ష్య సాలంకృతాం మాసాధ్యీం సుశీలాయ సుమేధసే ప్రేతోహం ప్రేక్షామి సర్వకామ్యార్థసిద్ధయే విశ్వంభరా విశ్వరూపా సాద్గుణ్య సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి శ్రీనాథు కమలాపతిః. కన్యాదానసుముహూర్తోऽస్తి భవంతో మహాంతో న గృహ్ణन्तు సుముహూర్తోऽస్తు.
अधः सीता सावित्री सुमङ्गलीर्यं वधूरिमागुं समेतवस्यता सौभाग्यमत्वै दत्तायाधास्तं विपरेतन श्रिये जातः श्रिय आनिर्याय श्रियम्बयोचरद्भ्यो ददाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्या समिधां दद्रोः माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे भद्रामि शुभगे रक्षत्वं भुवनत्रयं श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु प्रजापतिस्त्वामुखं राजानमसृजत तन्त्रयो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री सुमङ्गलीर्यं वधूरिमागुं समेतपश्यत सौभाग्यमत्वै दत्तायाधास्तं विपरेतन मेधिनी देवी वसुन्धरा स्यात् सुधा देवी वासवीः ब्रह्मवत्सः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే చెలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చెలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చెలువ సూర్య తేజపు పతిని మరలా చెలువ సూర్య తేజపు పతిని మరలా జలజాక్షంబుల సతియును జూచే జలజాక్షంబుల సతియును జూచే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే తారిణి బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే ఇమామగ్నిస్త్రాతాంగారమత్య ప్రజాంచతమతివాద్ తదేకం రాజావరుణ్ మనధామధేగు స్త్రీపుత్రమహన్నరోధాత్ స్వాహ ఇమమే వర్ణసుదేహముద్వాటముడియా స్వామవస్సురాజకే స్వాహ
तत्त्वायां ब्रह्मणा वदमानस्दाशाः सेजमानोभिर्भिः अहेडमानोवर्णे हवोदर्शिं समान आयुः प्रमोषि स्वाहा तन्नोऽग्ने वरुणस्य विद्वान् देवसेडवयासिष्ठाः यजुष्ठा वणितमस्वहिजानो विश्वाद्वेषां सुप्रमुत्य स्वाहा तत्तन्नोऽग्ने मो भवति नेतुस्यास्यावसोऽभ्युष्टौ अवयक्ष्मणो वरुणमृडानो विहिमृडीं सुहोनेधि स्वाहा तमग्ने अयास्यासन्मनसा यतः अयासन् हव्यमूषे यानो देहि वे जग्गु स्वाहा ओं भू स्वाहा ओं भू स्वाहा ओं स्व स्वाहा ओं भूर्भुवः स्व स्वाहा ऐतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसवितप्रासावीः ओं भूतिपुरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये ऐतेन मुनिस्वा हनुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवसवितप्रसवा इमां लाजान्ते आज्यमभिगार्याम् इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यवब्रोदे अग्नौ लाजानवपन्ति दीर्घायुरस्तरेपतिरेदन्तां ज्ञातयो मम स्वाहा उदाजुषा स्वायुषोदो हृदेनागमृथेनोत्तर्जन्यस्य पुष्पेणोदस्थामृतागम् अनु विश्वावदत्तया धारावदन्या इव अतिगाहे महिद्विषः इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्युवब्रूदे अग्नौ लाजानोपन्ति दीर्घायुरस्तरेपतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदो हृदेनागमृथेनोत्तर्जन्यस्य पुष्पेणोदस्थामृतागम् अनु विश्वावदत्त्वया वयं धाराधन्या इव अतिगाहे महिद्विषः इमां लाजानोपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्युवब्रूदे अग्नौ लाजानोपन्ति दीर्घायुरस्तरेपतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदो हृदेनागमृथेनोत्तर्जन्यस्य पुष्पेणोदस्थामृतागम् अनु विश्वावदत्त्वया वयं धाराधन्या इव अतिगाहे महिद्विषः ओं भूस्वाहा ओं भूस्वाहा ओं स्वस्वाहा ओं भूर्भुवः स्वस्वाहा ऐतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्वतेन मुखस्थाः देवसवितप्रासावीः ओं भूतिपुरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमान्ते सर्वमन्तर्विर्यातनात्तप्रायश्चात्थमतो देवादिवैष्णवं होष्ये ऐतेन मुनिस्वा हनुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवसवितप्रसवा अतो देवावन्तरतो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रयधान देवतं समूढभस्वां श्रे स्वाहा त्रीणिपदा विचक्रमे विष्णुगोपादाभ्या तदधर्मान् धारयन् स्वाहा विष्णोः कर्माणि प्रसिद्धेन्द्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा प्रसन्सूर्यः दिवि वचक्षादग् स्वाहा तद्यप्रासो वन्यवो जाध्रवागं दशविन्दते विष्णोरित्रं पदग् स्वाहा ओं भूस्वाहा ओं भो स्वाहा ओं स्वस्वाहा ओं भूर्भुवः स्वस्वाहा इतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसवितप्रासावीः ओं भूतिपुरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलसिद्धं परिष्ठातन्त्रं करिष्ये तेन मुनिस्वा हनुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवसवितप्रसवा यतस्य कर्मणोत्तिरेदं विद्यानेन महाकरम् अग्निसृष्टं करोतु स्वाहा अग्नेः सृष्टगते स्वतः तावतेनां कामानागसमुत्रित्रे स्वाहा अग्नेः स्वाहा अग्ने नदाय स्वाहा अग्ने नभदे स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा अग्नेष्टगते स्वाहा वास्तुपते नमो वास्तुपते स्वाहा इन्मात्मनम् इन्दाभूदग्निस्तत्पनरः जातवेदाभिषणे स्वाहा पुनरग्निष्टक्षरात् पुनेन्द्र बृहस्पति पुनर्म्याश्व्याञ्जक्षात्मक्षो स्वाहा इष्टेभ्यः स्वाहा वचननिष्ठेभ्यः स्वाहा भेजन्दृष्टैः स्वाहा निष्कृत्यै स्वाहा दिवराध्यैः स्वाहा देवीभ्यः स्वाहा तनूभ्यः स्वाहा वृद्धैः स्वाहा समृद्धैः स्वाहा सर्वसमृद्धैः स्वाहा आश्रावितमत्याश्रावितं वषट्कृतमत्यनोक्तं चेग्ने अतिरिक्तं कर्मणे क्षीणमग्नपर्वाणि प्रतिनेति कल्पयन् स्वाहा यदोऽस्यसि धीमे स्वाहा समिधसि तेजोस्तेजोमेधेहि स्वाहा यमस्य धीमे मृत्योर्मे स्वाहा सूर्यस्य धीमे चक्षुर्मे पाहि स्वाहा सोमस्य धीमे चित्तं मे पाहि स्वाहा वायोर्धीमे प्राणान् मे पाहि स्वाहा ब्रह्मणो धीमे बुद्धिं मे पाहि स्वाहा
सप्तते अग्नि समित सप्तिपा सप्तश सप्धाम प्रियाणि सप्तहोत्राः सप्धात्वा सिन्ति सप्तयोनिरावृण स्वागतेन स्वाहा अग्निर्भक्तं वेदिर्भक्तं द्योर्भक्तं पृथिवीभक्तं औषधो वनस्पतिं दर्भाश्रये भक्तं अग्निजीर्णं वेदिर्जीर्णं द्योर्जीर्णं पृथिवीजीर्णं औषधो वनस्पतिं दर्भाश्रये जीर्णं समन्तां भयवेशावतेन समादित्यैरुषसम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यत्स्वाहा सप्तते अग्ने समित सप्तैष्वा सप्तश सप्ताम प्रियाणि सप्तहोत्राः सप्तधात्वा सप्तयोनिरावृणस्वागतेन स्वाहा अग्निस्त्रिपदो देवस्त्रिपदो ब्रह्माद्यास्त्रिप्यन्तां मोषते वनस्पतिं दर्वासे दीप्यन्तां वेदक्षप्रदा महाप्रदा साक्षीमस्तृप्यन्तां वितेन मुगस्ताः अनुतेन मुगस्ताः सस्तेन मुगस्ताः देवताप्रासाः वैत्र में भूया स्वाहा पूर्णम से पूर्णम में भूया स्वाहा अक्षतमक्षचर्य समामि शांति देवा दक्षता परिमणया सदनमसि सर्वान् समूह्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष आप्यायन्त्वामिति जुहोति आप्यायन्त्वामा भवोषधयो मरुदां प्रषदयश्च दिवं गच्छ ततो नो वृष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनं भूतस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्भूतिः आदित्यस्वामो नमः त्र्यायुषं जमदग्नेः कश्यपस्य त्र्यायुषं त्रिदेवानां त्र्यायुषं तन्मे अस्तु त्र्यायुषं दीर्घायुत्वाय बलाय शताय शतं च वर्षे त्र्यायुषम् भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्धूतिः आदित्यः सोमो नमः त्र्यायुषं जमदग्नेः कश्यपस्य त्र्यायुषं त्रिदेवानां त्र्यायुषं तन्मे अस्तु त्र्यायुषं दीर्घायुत्वाय बलाय शताय शतं च वर्षे त्र्यायुषम् आपोहिष्टामय भुवस्थानवोजेदादन महेरणाशिष्ये यवपश्चपदमारतस्य भार्यतेन उषतीरिव मात्रः तस्मारगमाभूषक्ष्यायुमदा आपो जने राजनः यत्यग्ने तेजस्विनाहं तेजस्वी भूयासं नित्यग्ने यत्तस्विनाहं भूयासं हरस्ते भूयासं मयि प्रजां मयि सूर्योद्राजो दातु विभ्राजमानस्तरसमध्या समावृषभो रोहिताक्षसूर्यो विपश्यन्मनसाप्नातु वञ्च मे सदस्य मे यज्ञवदते नमश्च यतेः न्यूनं तस्मै ते पदरेत्तं तस्मै ते नमः बालकदम्बा च दम्बा सत्यहीनं वा पुष्पहीनं वा होत्रहीनं वा हुतिर्तारुपाग्नेय जातवे से भवान् प्रज्जरितवो नमः मन्त्रहीनं क्रियाहीनं भक्तिहीनं दासना निकृन्तभया देवान् प्रपूर्णन्तस्मै कायेन वाचा मनसेन्द्रियर्वा वृद्ध्यात्मना वा प्रकृते स्वभावात् करोमीद्य सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः यथास्थानं प्रवेशयामि अग्निपुरुषाय नमः गुडोभारं निवेदयामि आज्योभारं निवेदयामि अग्निम् आदित्यं वरिष्ठ सर्वं श्रीभुनीलासमे श्रीनिवासार्पणमस्तु।
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరు కల జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు.